श्रीगणेशाय नमः। अथ श्री शनि स्तोत्र। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः। इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं। शनिदेवाय नमः। अथ श्री राहु स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वर्भानुर्भानुमीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुतुन्दः सैंहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः। पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलं। विरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहवे नमः। अथ श्री केतु स्तोत्रम्। सैंहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवम ग्रहश्चेति द्विजोत्तम। केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्यः प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज। धनं धान्यं धरां धर्मं कीर्तिम् आयुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनातिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठ्यप्रसाधकाः। पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। केतवे नमः। अथ श्री नवग्रह स्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं
चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः श्रीनवग्रह देवार्पणमस्तु। अथ श्री शनि स्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनिः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं शनिदेवाय नमः। अथ श्री राहु स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुमीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुतुन्दः सैंहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलं विरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहवे नमः। अथ श्री केतु स्तोत्रम्। सैंहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवम ग्रहश्चेति द्विजोत्तम केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्यः प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिम् आयुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनातिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठ्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। केतवे नमः। अथ श्री नवग्रह स्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं
विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणा प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रयः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः श्रीनवग्रह देवार्पणमस्तु। अथ श्री शनि स्तोत्र। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनिः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं शनिदेवाय नमः। अथ श्री राहु स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वर्भानुर्भानुमीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुतुन्दः सैंहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलं विरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहवे नमः। अथ श्री केतु स्तोत्रम्। सैंहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवम ग्रहश्चेति द्विजोत्तम केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्यः प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं
कीर्तिम् आयुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनातिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददति ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठ्यप्रसाधकाः पितॄणां प्रीतिदायिते नवग्रहमहास्तवाः केतवे नमः। अथ श्री नवग्रह स्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीनवग्रह देवार्पणमस्तु। अथ श्री शनि स्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनिः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं शनिदेवाय नमः। अथ श्री राहु स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुमीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुतुन्दः सैंहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलं विरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहवे नमः। अथ श्री
केतु स्तोत्रम् सैंहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवम ग्रहश्चेति द्विजोत्तम केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्यः प्रयत्नतः नवग्रहस्तवाध्यायम् यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिम् आयुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनातिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददति ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठ्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः केतवे नमः। अथ श्री नवग्रह स्तोत्रम् जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रयः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीनवग्रह देवार्पणमस्तु। अथ श्री शनि स्तोत्रम् सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनिः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं शनिदेवाय नमः। अथ श्री राहु स्तोत्रम् राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः
स्वरभानुर्भानुमीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुतुन्दः सैंहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलं विरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः राहवे नमः। अथ श्री केतु स्तोत्रम्। सैंहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवम ग्रहश्चेति द्विजोत्तम केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्यः प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिम् आयुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनातिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठ्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः केतवे नमः। अथ श्री नवग्रह स्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रयः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीनवग्रह देवार्पणमस्तु। अथ श्री शनि स्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः
तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं शनिदेवाय नमः। अथ श्री राहुस्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वर्भानुर्भानुमीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुतुन्दः सैंहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलं विरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहवे नमः। अथ श्री केतुस्तोत्रम्। सैंहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवम ग्रहश्चेति द्विजोत्तम केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्यः प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिम् आयुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनातिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठ्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। केतवे नमः। अथ श्री नवग्रहस्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति
नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीनवग्रह देवार्पणमस्तु। अथ श्री शनि स्तोत्र। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः। इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं। शनिदेवाय नमः। अथ श्री राहु स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वर्भानुर्भानुमीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुतुन्दः सैंहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः। पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलम्। विरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमम्। सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहवे नमः। अथ श्री केतु स्तोत्रम्। सैंहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवम ग्रहश्चेति द्विजोत्तम। केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्यः प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज। धनं धान्यं धरां धर्मं कीर्तिम् आयुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनातिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठ्यप्रसाधकाः। पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। केतवे नमः। अथ श्री नवग्रह स्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं। प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं।
हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः श्रीनवग्रह देवार्पणमस्तु। अथ श्री शनि स्तोत्र। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनिः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं शनिदेवाय नमः। अथ श्री राहु स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुमीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुतुन्दः सैंहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलं विरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहवे नमः। अथ श्री केतु स्तोत्रम्। सैंहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवम ग्रहश्चेति द्विजोत्तम केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्यः प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिम् आयुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनातिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठ्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। केतवे नमः। अथ श्री नवग्रह स्तोत्रम्।
जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रयः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः श्रीनवग्रह देवार्पणमस्तु। अथ श्री शनि स्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनिः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं शनिदेवाय नमः। अथ श्री राहु स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुमीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुतुन्दः सैंहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलं विरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहवे नमः। अथ श्री केतु स्तोत्रम्। सैंहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवम ग्रहश्चेति द्विजोत्तम केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै
स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्यः प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिम् आयुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनातिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददति ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठ्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः केतवे नमः। अथ श्री नवग्रह स्तोत्रम् जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रयः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीनवग्रह देवार्पणमस्तु। अथ श्री शनि स्तोत्रम् सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनिः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं शनिदेवाय नमः। अथ श्री राहु स्तोत्रम् राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वर्भानुर्भानुमीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुतुन्दः सैंहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा
तस्य नश्यति केवलं विरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहवे नमः। अथ श्री केतु स्तोत्रम्। सैंहिकेयो धूमनाम दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवम ग्रहश्चेति द्विजोत्तम केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्यः प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिम् आयुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनातिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठ्यप्रसाधकाः पितॄणां प्रीतिदायिते नवग्रहमहास्तवाः। केतवे नमः। अथ श्री नवग्रह स्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीनवग्रह देवार्पणमस्तु। अथ श्री शनि स्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्थवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनिः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं
शनिदेवाय नमः। अथ श्री राहु स्तोत्रम्। राहुर्दानवमन्त्री च सिंहिका चित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुमीतिदः ग्रहराजः सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुतुन्दः सैंहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दंष्ट्री रक्तनेत्रो महोदरः पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः यः पठेन्महती पीडा तस्य नश्यति केवलं विरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं सततं पठते यस्तु जीवेद्वर्षशतं नरः। राहवे नमः। अथ श्री केतु स्तोत्रम्। सैंहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवम ग्रहश्चेति द्विजोत्तम केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्यः प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिम् आयुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनातिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठ्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। केतवे नमः। अथ श्री नवग्रह स्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रयः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीनवग्रह देवार्पणमस्तु।